श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं चतुरधिकशततमः सर्गः। सतुमोहात् सुसङ्क्रुद्धः कृतान्तवलचोदितः क्रोधसंरक्तनयनो रावणसूतमब्रवीत्। हीनवीर्यमिवाशक्तं पौरुषेण विवर्जितं भीरुं लघुमिवासत्वं विहीनमिव तेजसा विमुक्तामिव यायाभिरस्त्रैरिव बहिष्कृतं मामवज्ञाय दुर्बुद्धे स्वया बुद्ध्या विचेष्टसे किमर्थं मामवज्ञाय मच्छन्दमनवेक्ष्य च त्वया शत्रुसमक्षं मे रथो ययम अपवाहितः। त्वयाद्य हि ममानार्य चिरकालमुपार्जितं यशो वीर्यञ्च तेजश्च प्रत्ययश्च विनाशितः। शत्रोः प्रख्यातवीर्यस्य रञ्जनीयस्य विक्रमैः पश्यतो युद्धलुब्धोऽहं कृतः का पुरुषस्त्वया यत्त्वं कथमिदं मोहान्न चेत् वहसि दुर्मते सत्योऽयं प्रतितर्को मे परेण त्वम् उपस्कृतः। न हि तद्विद्यते कर्म सुहृदो हितकाङ्क्षिण रिपूणां सदृशं त्वेदत् अत्तवय्यैत तदनुष्ठितम्। निवर्तय रथं शीघ्रं यावन्नापैति मे रिपुः यदि वा दुषितोऽसि त्वं स्मर्यते यदि मे गुण एवं परुषमुक्तस्तु हितबुद्धिरबुद्धिना अब्रवीत् रावणं सूतो हितं सानुनयं वचः। न भीतोऽस्मि न मूढोऽस्मि नोपजप्तोऽस्मि शत्रुभिः न प्रमत्तो न निःसृग्धो विस्मृता न च सत्क्रिया यथा तु हितकामेन यशश्च परिरक्षता स्नेहप्रसन्नमनसा हितमित्यप्रियं कृतं नास्मिन्नर्थे महाराज त्वं मां प्रियहिते रतम्। कश्चिल्लघुरिवा नार्यो दोषतो गन्तुमर्हसि श्रूयतां प्रतिवादास्यामि यन्निमित्तं मया रतः। तदीवेग इवाम्भोभिः संयुगे विनिवर्तितः श्रमं तवावगच्छामि महतारणकर्मणा। न हि ते वीर्यसौमुख्यं प्रकर्षं नोपधारये रथोद्वहनविक्लि खिन्नाश्च भग्ना मे रथवाजिनः दीना घर्मपरिश्रान्ता गावो वर्षहता इव निमित्तानि च भूयिष्ठं यानि प्राडुर्भवन्ति नः। तेषु तेष्वभिपन्नेषु लक्षयाम्य प्रदक्षिणं देशकालौ च विज्ञेयौ लक्षणानीङ्गदानि च दैन्यं हर्षश्च खेदश्च रथिनश्च महाबल रतलनिम्नानि भूनेश्च समानि विषमानि च युद्धकालश्च विज्ञेयः परस्यान्तरदर्शनम् उपयानपयाने च स्थानं प्रत्यप सर्पणं सर्वमेतद्रतस्तेन ज्ञेयं रथकुटुम्बिना। तव विश्रामहे स्तु तथैषां रथवाजिनां रौद्रं वर्जयता खेदं क्षमं कृतमिदं मया स्वेच्छया न मया वीररथोभ्यम
अपवाहिनः भर्तुस्नेहपरीतेन मद्मयेदं यत्कृतं प्रभो आज्ञापय यथा तत्त्वं वक्ष्यस्यरिनिषूदन तत्करिष्याम्यहं वीरगता नृण्येन चेतसा सन्तुष्टस्तेन वाक्येन रावणस्तस्य सारथेः प्रशस्यैनं बहुविधं युद्धलुब्धो ब्रवीदितम् रथं शीघ्रमिमं सूत राघवाभिमुखं नय नाहत्वा समरे शत्रून्निव निवर्तिष्यति रावण एवमुक्त्वा रथस्तस्य रावणो राक्षसेश्वरः ददौ तस्य शुभं हेकं हस्ताभरणमुत्तमम् श्रुत्वा रावणवाक्यानि सारथिः सन्न्यवर्तत ततो द्रुतं रावणवाक्यचोदितः प्रचोदयामास हयांस सारथिः स राक्षसेन्द्रस्य ततो महारथः क्षणेन रामस्य रणाग्रतोऽभवत् इत्याश्रये श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे चतुरधिकशततमः सर्गः।